इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचिका निधितिवारी। आदौ मुख्यवार्ताः। प्रधानमन्त्रिणा नरेन्द्रमोदिना अद्य नवदिल्ल्याः भारतमण्डपे 25,200तमवर्षीयम् NXT इति सम्मेलनं सम्बोधयता निगदितं यत् अनेकेभ्यः दशकेभ्यः विश्वेन भारतं बैंक ऑफिस इति मानितं, परञ्च सम्प्रति भारतं विश्वस्य नवीन यन्त्रागारत्वेन उदीयमानं भवतीति। केन्द्रीय गृहमन्त्रिणा अमितशाहेनाद्य मणिपुरराज्ये सुरक्षास्थितेः समीक्षायै नवदिल्ल्यां समीक्षोपवेशनं समाहूतम्। अमेरिकादेशः सूचितवान् यत् यूक्रेनदेशस्य राष्ट्रपतिः वोलोडिमिर ज़ेलेन्स्की इत्येषः ओवल ऑफिस इत्यत्र कार्यालये सञ्जाताय मौखिकविवादाय राष्ट्रपतिं ट्रम्प इत्येनं याचनाम् अभियाचेत्। अपि च सुरक्षाविपत्तिम् आलक्ष्य ताइवानदेशेन 7 विश्वविद्यालयाः प्रतिबन्धिताः, ये चीनदेशस्य राष्ट्रियरक्षायाः 7 पुत्राः इति उच्यन्ते। सम्प्रति वार्ताः विस्तरेण। प्रधानमन्त्रिणा नरेन्द्रमोदिना निगदितं यत् सकलं हि विश्वम् 21शताब्द्याः भारतं प्रति उत्कण्ठया पश्यतीति। अद्य नवदिल्ल्याः भारतमण्डपे 25,200तमवर्षीयम् NXT इति सम्मेलनं सम्बोधयन् श्रीमोदी अवदत् यत् विश्वस्मात् जनाः एनं भारतदेशं ज्ञातुं जिज्ञासायुतदृष्ट्या सह समागच्छन्तीति। यत्र निरन्तरं सकारात्मकवार्ताः निर्मीयन्ते, प्रतिदिनं च नूतनाः विषयाः भवन्ति। सः अपि अवदत् यत् प्रयागराजनगरे सम्पन्नः एकतायाः संगमः महाकुम्भः सम्पूर्णे विश्वे विस्मयं जनयति यत् कथं कोटिशः जनाः नद्याः तटे अस्थायीनगरे पवित्रं स्नानं समाचरितवन्तः। अभी 26 फरवरी को ही प्रयागराज में एकता का महाकुंभ संपन्न हुआ है। पूरी दुनिया हैरान है कि कैसे एक अस्थायी शहर में एक टेम्पररी व्यवस्था, नदी के तट पे करोड़ों लोगों का आना, सैकड़ों किलोमीटर की यात्रा करके आना और पवित्र स्नान करके भाव से भर जाना। आज दुनिया भारत की ऑर्गेनाइजिंग और इनोवेटिंग स्किल्स देख रही है। असौ अग्रे अवोचत् यत् सम्प्रति आयुषोत्पादः योगश्च वैश्विकस्तरे गण्येते, अपि च अनेकेभ्यः दशकेभ्यः विश्वेन भारतं बैंक ऑफिस इति मानितं, परञ्च सम्प्रति भारतं विश्वस्य नवीनं यन्त्रागारं भवतीति। साम्प्रतं च एकमात्रं कार्यबलं नास्ति, अपितु विश्वशक्तिकेन्द्रत्वेन भारतं उदीयमानं वर्तते। असौ उल्लिखितवान् यत् येषां वस्तूनां देशः आयातं कुर्वन् आसीत्, अधुना तेषाम् उत्पादनानां स्थानीयस्तरे भवतीति उत्पादनम्, अपि च देशोऽयं तेषाम् उत्पादानां निर्यातकेन्द्रत्वेनापि उदीयमानो वर्तते। प्रधानमन्त्रिणा निर्धारित लक्ष्याणां प्राप्तीनां श्रेयः न्यूनतम प्रशासनम् अधिकतमं शासनम् इत्येतस्मै मन्त्राय प्रदत्तः। अनेनोक्तं यत् भारतम् असीमित नवाचाराणां भूमिः अपि अस्ति। आज भारत का कृषि उत्पादन रिकॉर्ड स्तर पर है। 10-11 साल पहले जो कृषि उत्पादन 265 मिलियन टन के करीब था, वो अब बढ़कर 330 मिलियन टन से ज्यादा हो गया है। इसी तरह बागवानी में जुड़ा उत्पादन बढ़कर 350 मिलियन टन से ज्यादा हो गया है। ये हमारी सरकार के बीज से बाजार तक की अप्रोच का परिणाम है। प्रधानमन्त्री नरेन्द्रमोदी प्रत्यपादयत् यत् अस्य वर्षस्य केन्द्रीयार्थसंकल्पनापत्रस्य उद्देश्यं कृषिक्षेत्रम् अधिकं स्थितिस्थापकत्वं समृद्धं च कर्तुं भवतीति। प्रधानमन्त्री मोदी अद्य कृषि ग्रामीण समृद्धौ अर्थसंकल्पनापत्रस्य पश्चादेव एकाम् आभासीय कार्यशालां सम्बोधयन् कथितवान् यत् देशस्य विकसित भारतस्य लक्ष्यं प्रति अग्रे वर्धितुं संकल्पः सुस्पष्टो वर्तते। असौ अग्रे अवोचत् यत् कृषिक्षेत्रं विकासस्य प्रमुखमाध्यमम् इति मन्यमानं प्रशासनं कृषकाणां कृते गौरवपूर्वकं स्थानं प्रददात्।
कृषि सेक्टर का विकास और हमारे गांवों की समृद्धि। पीएम किसान सम्मान निधि योजना 6 साल पहले लागू की गई थी। इस योजना के तहत अब तक लगभग 4.25 लाख करोड़ रुपए किसानों को मिल चुके हैं। इतनी राशि करीब करीब 11 करोड़ किसानों के खाते में सीधे पहुंचाई गई है। 6,000 रुपये सालाना की इस आर्थिक मदद से ग्रामीण अर्थव्यवस्था सशक्त हो रही है। अमुना भणितं यत् वयं मिलित्वा भारतस्य निर्माणार्थं कार्यं कुर्वन्तः स्मः, यत्र कृषकाः समृद्धाः सशक्ताः च भवेयुः इति। श्रीमोदिना प्रतिपादितं यत् अस्माभिः द्वयोः प्रमुखयोः लक्ष्ययोः कृते कार्यं विधीयते, ययौ कृषिक्षेत्रस्य विकासः अथ च ग्रामाणां समृद्धिः स्तः। प्रशासनेन केन्द्रीयार्थ संकल्पपत्रे प्रधानमन्त्री धनधान्य कृषि योजना समुद्घोषिता, यस्याः अन्तर्गतं देशे अल्पमानानां कृषि उत्पादकयुतानां 10 जनपदानां विकासाय ध्यानं प्रदास्यते। प्रियाः श्रोतारः, संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ च न्यूज ऑन एआईआर इति चलदूरभाषीय तन्त्रांशे अपि समुपलब्धो भविष्यति। प्रधानमन्त्री नरेन्द्र मोदी अद्य श्रीलंकादेशस्य प्राक्तनेन राष्ट्रपतिना रानिल विक्रमसिंघे इत्यमुना सह तथा च ऑस्ट्रेलियादेशस्य पूर्वप्रधानमन्त्रिणा टोनी एबॉट इत्यनेन साकं नवदिल्ल्याम् आयोजिते NXT इत्यभिनामधेयके सम्मेलने मेलनं कृतवान्। एकस्मिन् सामाजिकान्तर्जालीय सन्देशपटले श्रीमोदिना विविधेषु विषयेषु श्रीविक्रमसिंघे इत्येतस्य दृक्पातस्य प्रशंसा विहिता। तत्रैव ऑस्ट्रेलियादेशीयेन पूर्वप्रधानमन्त्रिणा सह मेलने हर्षः प्रकटयता श्रीमोदिना उल्लिखितं यत् श्री एबॉट इत्यसौ सर्वदैव भारतस्य मित्रमस्ति। प्रधानमन्त्री एतस्मिन् कार्यक्रमे रूसदेशस्य प्रमुखान्तरिक्षयात्रिणा ओलेग आर्टेमयेव इत्येतेन, लेखकेन एलेक् रॉस इत्यनेन, प्रमुखामेरिकीय भौतिक वैज्ञानिकेन डॉ ब्रायन ग्रीन इत्यमुना साकमपि मन्त्रणां समाचरितवान्। केन्द्रीय गृहमन्त्रिणा अमित शाहेन अद्य मणिपुरराज्ये सुरक्षास्थितेः समीक्षायै नवदिल्ल्यां समीक्षोपवेशनम् एकं समाहूतम्, तथा च मार्चमासस्य 8 दिनांकात् राज्यस्यास्य सर्वेषु मार्गेषु जनानां निर्बाधतया आवागमनं सुनिश्चेतुं निर्देशो अपि प्रख्यापितः। मणिपुरस्य राज्यपालस्य अजय कुमार भल्ला इत्येतस्य उपस्थितौ अस्य समीक्षोपवेशनस्य अध्यक्षतां कुर्वन् श्री शाहः मार्गेषु अवरोधं जनयमानानां जनानां विरुद्ध काठिन्यं कार्याचरणं कर्तुं निर्देशं प्रदत्तवान्। श्री शाहः निर्दिष्टवान् यत् मणिपुरस्य अन्ताराष्ट्रिय सीमायां निर्दिष्टानां प्रवेशस्थानानाम् उभयोः स्थानयोः वेष्टनकार्यं यथाशीघ्रं समापयेत्। उपवेशनावधौ श्री शाहः मादकद्रव्याणाम् अवरोधनं कृत्वा प्रोक्तवान् यत् नरेन्द्रमोदी प्रशासनं मणिपुरराज्ये स्थायि शान्तिं स्थापयितुं पूर्णतया प्रतिबद्धं वर्तते। छत्तीसगढ़े सुकमा मण्डले अद्य सुरक्षाबलेन सह जाते संघर्षे 2 माओवादिनौ मारितौ। किस्तराम क्षेत्रे माओवादिनाम् उपस्थितेः विषये गुप्तचरसूचनां प्राप्तेः अनन्तरं डीआरजी सीआरपीएफ इत्येतयोः संयुक्तदलं तं क्षेत्रं गतम्। उत्तराखण्डस्य चमोली मण्डलस्य माणाग्रामे हिमस्खलनस्य अनन्तरं उद्धारकाः 50 श्रमिकान् सुरक्षिततया निष्कासितवन्तः इति अधिकारिणः उक्तवन्तः। 5 श्रमिकाणाम् अन्वेषणप्रयासाः निरन्तरं प्रचलन्ति। इदानीम् अधिकारिणः 4 व्रणितश्रमिकाणां मृत्योः पुष्टिं कृतवन्तः। अमेरिकीय विदेशमन्त्री मार्को रूबिया इत्यसौ सूचितवान् यत् यूक्रेनदेशस्य राष्ट्रपतिः वोलोडिमिर जेलेन्स्की इत्येषः ओवल ऑफिस इत्यत्र कार्यालये सञ्जाताय मौखिकविवादाय राष्ट्रपतिं ट्रम्प इत्येतं याचनाम् अभियाचेत्। प्रियाः श्रोतारः, संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले श्रोतुं शक्यते। इति वार्ताः।